व्याख्या मुद्रां कर सर सिजय पुस्तकं शंख चक्रे बिभ्रत भिन्न स्फटिक रुचिरे पुंडरीके निषण अमलान श्री रमृत विशदैरंश विप्लव जन्मां आविर्भूयात् दनघ महिमा मानसे वागधीश कृष्णाय वासुदेवाय हरये परमात्मने प्रणत क्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इतियामुखपटले संबद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदया सज्जनाः एतस्य संस्कृत शौर्यम् इतियामुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्य महाभाष्य व्याख्याने। मान्याः यथा जानन्ति साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य द्वितीयानिकस्य व्याख्यानं चलति। पूर्वदिने बहुभिश्चान्तोदात्तात् इति सूत्रं यावत् व्याख्यानं संजातम् अद्य पूर्वं स्वाङ्गाच्चोपसृजनादसंयोगोपधात् इति सूत्रस्य व्याख्यानं पूर्वं काशिकारीत्या अनन्तरं महाभाष्यरीत्या भवति। तत्रादौ काशिकाकारेण एतस्य सूत्रस्य व्याख्यानं इत्थं विहितम्। तत्र एवमस्ति, अत्र पूर्वसूत्रात् बहुव्रीहिश्चान्तोदात्तात् इति सूत्रात् बहुव्रीहि इत्यस्य अन्तोदात्तस्य इत्यस्य या अनुवृत्ति साति स अत्र निवृत्त्यते। एवमेव इतः पूर्वं यत् सूत्रमस्ति तादल्पाख्यायं समासूत्रात् अक्तात् इत्यस्यापि अनुवृत्तिः बहुव्रीहिश्चान्तोदात्तात् इति सूत्रे भवति, तस्यापि अनुवृत्तिः अत्र निवर्त्यते। अतैव काशिकाकारः कथयति बहुव्रीहेः अक्तान्तात् अन्तोदात्तात् इति सर्वं निवृत्तम्। अर्थात् बहुव्रीहि इत्यस्यापि अनुवृत्तेः निवृत्तिर्भवति, तान्तात् इत्यस्यापि निवृत्तिर्भवति, अन्तोदात्तात् इत्यस्यापि निवृत्तिर्भवति। किन्तु पूर्वसूत्रे अस्वाङ्गपूर्वपदाद्वा इत्यत्र यः वा इति पदं वर्तते तद् अत्र अनुवर्तते, वा ग्रहणम् अनुवर्तते इति वदति काशिकाकारः। तस्य एवम् एतस्य अर्थः भवति स्वाङ्गं यत् उपसर्जनम् असंयोगोपधं तदन्तात् प्रातिपदिकात् स्त्रियां वा ङीष प्रत्ययः भवति इति सूत्रार्थः। अर्थात् यः शब्दः तत्र भवेत् तत्र स्वाङ्गवाची भवेत्, अथ च उपसर्जनं भवेत्, तस्य शब्दस्य उपधायां संयोगः न भवेत्, असंयोगोपधम्। एवं भूतात् प्रातिपदिकात् स्त्रियां वर्तमानात् विकल्पेन ङीषप्रत्ययस्य विधानं भवति, यथा चन्द्रमुखी चन्द्रमुखा चन्द्रैव मुखं यस्याः सा इति विग्रहे अत्र समासः भवति, तेन अयं चन्द्रमुखशब्दः स्त्रियां वर्तते, फलतः अत्र स्वाङ्गवाचिशब्दः अत्र मुखशब्दः। तत्र उपसर्जनः अपि वर्तते, साक्षात् मुखं न कथयति, अति चन्द्र इव मुख वतीं कामपि नायिकां कथयति इति कृत्वा अत्र अथ च असंयोगोपधमपि वर्तते। एवं भूतः प्रातिपदिकः चन्द्रमुखप्रातिपदिकः, एवं भूतं प्रातिपदिकं चन्द्रमुख इति प्रातिपदिकं, तस्मात् स्त्रीत्ववीक्षाम् अत्र ङीषप्रत्ययः भवति, तदा चन्द्रमुखी इति रूपं निष्पद्यते। पक्षे यत् यदा तत्र ङीषप्रत्ययः विचूयतो हि वैकल्पिकः, अतः पक्षे अत्र ट्यापि सति चन्द्रमुखा इति भवति। एवम् अतिक्रान्तः केशान् अतिकेशी अतिकेशा माला, केशान् अतिक्रान्ता या माला सा अतिकेशी, अत्रापि तथैव अस्ति। अत्र केशशब्दः
स्वांगवाच्य भी वर्तते उन उपसर्जनों भी वर्तते संयोग उदय वर्तते अतत्र पिंगीशी कृते सती विकल विकल्प अतिकेशी भवति पक्षे अतिकेशा भवति अत्र स्वांगाति कथम अतीतम अत्र बहु यवा बहवः यवाः सन्ति यस्याः सा बहुयवा काचन स्त्री अत्र यव शब्दः स्वांगवाची नास्ति यदि उत्सर्जनं वर्तते तथापि स्वांग स्वांगवाचित्वाभावात् अत्र नीश प्रत्ययः न भवति एवम् उपसर्जनादित्यपि अशिखा अत्र अविद्यमाना शिखा यस्याः सा अशिखा अत्र शिखा शब्दः अत्र तादृशः अत्र उपसर्जनः नास्ति इति कृत्वा अत्र न भवति यन्न शिखा इति अशिखा एवम् अपि वक्तुं शक्यते अतः अत्र स्वांगत्वं स्वांगवाचित्वं यद्यपि वर्तते किन्तु उपसर्जनत्वं नास्ति इति कृत्वा अत्र न प्रवर्तते एवम् असंयोगोपधाति यथा सुगुल्फा गुल्फशब्दः अत्र संयोगोपधा वर्तते एवं सुपार्श्वशब्दोऽपि तत्र संयोगोधारता अतः सुगुल्फा शोभने गुल्फे यस्याः सा सुगुल्फा एवं शोभनं पार्श्वं यस्याः सा सुपार्श्व अत्र संयोग तत्र अनुपसर्जन उपसर्जनमपि वर्तते स्त्रीत्वमपि वर्तते तथापि अत्र किमस्ति बहुव्रीहि समासोऽपि वर्तते तथापि अत्र किमस्ति अत्र संयोगोपधा वर्तते असंयोगोपधासि अतः अत्र टापे भवति एव अंग गात्र कंठेभ्यः एवमेव अंग शब्दः गात्र शब्दः कंठ शब्दः यदा मृदूनि अंगानि यस्याः इति मृत्वंगी मृत्वंगा शोभनं गात्रं यस्याः सा सुगात्री सुगात्रा स्निग्धं कंठं यस्याः सा स्निग्धकंठी स्निग्धकंठा एवं रूपेण अनेन वार्तिकेन विधानं भवति अत्र एतस्य विषये किञ्चित् कथनमस्ति यत् स्वांगं किं कथ्यते तस्य विषये यद्यपि इयं कारिका भाष्येऽपि आगता किन्तु अत्रापि वर्तते अतः अद्रवं मूर्तिमत् स्वांगं प्राणिस्थम् अविकारजम् स्वांगं किं भवति यत् अद्रव भवति द्रवं न भवति द्रवति इति द्रवं ततो अन्यत् अद्रवम् एतं तात्पर्यं यत् द्रवं न भवति अद्रवं मूर्तिवद् वर्तते प्राणिस्थं भवति प्राणिषु तिष्ठति इति प्राणिस्थम् एवं भूतम् अविकारजं विकारजं न भवति एवं भूतं यत् अंगं तदेव स्वांगं कथ्यते अतस्थम अन्यत्र न तिष्ठति अतस्थम तत्र दृष्टम चेत तस्य चेत तत्तथा युतम एवं रूपणम यद् भवति तत् स्वांगम कथ्यते अर्थात अतस्थम इत्यस्य तात्पर्यं भवति संप्रति अप्राणिस्थम कदाचित् प्राणि दृष्टम चेत् तदपि स्वांगं भवत्यर्थ यथा केशादिकम् एमपि इत्युक्ते तत्र प्रतिमावयवानां मुखादीनां स्वांगत्वं न भवति प्राणिस्थत्वात् अतैव प्राणिस्थम् इत्युक्तं वर्तते एवं रूपेण एतस्य विचारः अत्र वर्तते एवं काशिकाग्रन्थे एतत् सूत्रस्य व्याख्यानं जायते अग्रे तावत् वयं भाष्य ग्रंथम पश्याम भाष्य की दृश्य विचार समागत स्वांगो स्वांगाचोपसर्जनात् इत्युच्यते किम स्वांगम नाम प्रथम ही प्रश्न स्वांग विषय वर्तते ये तो स्वांग विषय यावत् ज्ञान न स्यात् तर्हि तत्र सूत्र से अर्थ एव कथम समागच्छेत् इति धियैव पूर्वम् अयमेव प्रश्नः कृतः भगवता भाष्यकारेण यत स्वांगम नाम किम किम नाम स्वांगम इति अर्थात अत्र स्वांग शब्द इत्यत्रापि कः समासः किम स्वम अंगम स्वांगम आहुषित किमपि अन्यत लक्षणं भवति स्वांग शब्दस्य
इति धिया अत्र सामान्यस्त अत्र प्रश्नः यत् सामान्य रूपित अंग शब्दः चेतन शरीरा वयवे रूढः वर्तते अतः अत्र अंग शब्देन कस्य ग्रहणं स्यात् इति प्रश्नः उच्यते अद्रवम मूर्तिमत् स्वांगं प्राणिस्थम अविकारजम् अतस्थम तत्र च दृष्टं च तस्य चेत् तत् तथा युतम् इति एवम् एतस्य लक्षणम् अत्र विहितम् यः द्रवति तद्द्रवं भवति ततः अन्यत् यत् वर्तते तद् अद्रवम् अद्रवम् मूर्तिमत् अद्रवम् वर्तते अर्थात् द्रवरूपेण तस्य स्वरूपं भवति तेन मूत्रपुरुषादिकं यद् वर्तते तत्र अंगत्वं न सिद्ध्यति अतएव द्रवम् इति उच्यते एव मूर्तिः मूर्तिमत् इत्यत्र मूर्ति नाम काठिन्यम् तद्रूपेण तत्र स्वरूपं तस्य वर्तते अथवा असर्वगत द्रव्य परिमाणम् तद्रव्य परिमाणम् सर्वगत न भवति सा यस्यास्ति तद्रूपं तत्र मूर्तिमत् कथ्यते अर्थात् मूर्तिर्नाम असर्वगत द्रव्य परिमाणम् सा यस्य वर्तते तत् तत्र वस्तु मूर्तिमत् भवति एवं प्राणिस्थम् प्राणिषु तिष्ठति इति प्राणिस्थम् प्राणिषु एव भवति सर्वत्र अन्यत्र न भवति अविकारजम् अविकारजम् इत्युक्ते विकारः अर्थात् वातादि वैषम्यं विकारः तस्माद् यत्र न भवति एवं भूतं यद् वर्तते अप्राणिस्थम् अपि सम्प्रति यत् पूर्वं प्राणिनिदिष्टं तदपि स्वांगं कथ्यते यथा रथ्या पतिताः केशाः एते भी प्राणिनः भवन्ति कदाचित् प्राणिषु भवन्ति तस्य चेत् तत्तथा युतम् तस्य चेत् अर्थात् अप्राणिनः अपि मुखास्वांगं भवति यदि यथा प्राणिना तत्सम्बन्धं तथैव अप्राणिनामपि सम्बन्धं वर्तते केवलं प्राणिस्थमेव नास्ति प्राणिस्थानां प्राणिष्वपि वर्तते अप्राणिष्वपि वर्तते मूर्त्यादिषु अतएव अप्राणिनोपि अत्र तथा भवति एवं अप्राणिनोपि मुखं स्वांगं भवति यदि यथा प्राणिना तत्सम्बन्धं तथैव प्राणिनापि सम्बन्धम् अतः भाष्यकार कथयति अप्राणिनः अपि स्वांगं भवति अतएव तस्य चेत् तत्तथा युतम् अर्थात् अत्र सामान्यरूपेण यत् अप्राणिषु दृश्यते तत् प्राणिष्वपि दृश्यते अप्राणिनां तथा युक्तं चेत् अप्राणिनोपि तथैव उक्तं वर्तते तथा युतं तस्य चेत् तत्तथा तस्य अप्राणिनस्य अप्राणिना चेत् तस्य स्वरूपं तथैव प्राणिष्वपि तस्य स्वरूपं वर्तते एवं रूपेण मुखादिकं यद्वर्तते तस्य स्वरूपं तत्र साङ्गत्वेन गृहीतुं शक्यते एतस्यैव पद्यस्य अग्रेपि व्याख्यानं भवति यथा अद्रवम् इति उक्तं वर्तते अद्रवम् इति किमर्थं बहुलोहिता बहुलोहिता बहुलोहितं यस्यां सा बहुलोहिता अत्यधिक रक्तवती या वर्तते अत्र लोहित शब्दः यः वर्तते स द्रव वर्तते द्रववाचि भवति अतः अत्र प्रत्ययः न भवति अनेन सूत्रेण नैतदस्ति बहुवचो नेति प्रतिषेधो भविष्यति अत्र बहुवच वर्तते अतः बहुवचः न इति प्रतिषेधः अत्र बहु प्रतिषेधः न भविष्यति इदं तर्हि बहुकफा बहुकफम् अस्ति यस्याः अत्र बहुकफा इति भवति अत्र बहुलोहिता इत्यत्र बहुवचत्वादेव प्रतिषेधः अर्थात् अत्र अद्रवम् इति नेन तस्य प्रतिषेधस्य आवश्यकता न भवति अत्र बहुवचित्यस्यैव अत्र अभावात् माने बहुवचत् बहुवचत्वं सत्वात् अत्र न भवति इति वदति अयम् इति वदति भाष्यकारः अग्रे तत्र बहुकफा इति प्रयोगः दत्तः
अत्र कप शब्द त्यच वर्तते अतः अत्र एतस्य ग्रहणं भवति अथ च तद्रवमपि भवति इति कृत्वा अत्र ङीष प्रत्ययः न भवति अद्रवम इति मूर्तिमतः अद्रवम इति स्वांगस्य लक्षणस्य सत्वात् एवं मूर्तिमत् इति किमर्थम् यथा बहुबुद्धि बहुमनः बहुवी बुद्धि यस्याः सा बहुबुद्धि एवं बहुमनम् मनः यस्याः सा बहुमनः अत्रापि बुद्धि शब्दः मन शब्दः यद्यपि अंगत्वेन भवति कदाचित् किंतु मूर्तिमत् नास्ति तस्य काचन मूर्तिर्नैव दृश्यते इति कृत्वा अत्रापि स्वांगत्वाभावात् अत्र ङीष प्रत्ययस्य विधानं भवति इदं तर्हि बहुज्ञान नैतदस्ति अति एवं क्षमता नैत अर्थात एतदपि उदाहरणं भवितुमर्हति कथम् अकारान्तात् अकारान्तः अकारान्तं तदुदाहरणं भवतु अत्र बुद्धि इति शब्दः इकारान्तः मनःशब्दः अत्र सकारान्तः अतः अत्र एतद् उदाहरणं भवतु अतएव इदं तर्हि बहुज्ञान बहुज्ञानम् अस्ति यस्या स बहुज्ञान अत्र भौरिः समासः अपि वर्तते किन्तु अत्र ज्ञानशब्दः यः वर्तते सः मूर्तिमत् तत्र नास्ति इति कृत्वा अत्र ङीष न भवति प्राणिस्थम् इति किमर्थम् यथा सुलक्षण मुखाशाला सुलक्षण मुखम यस्या सा सुलक्षण मुखाशाला अत्र मुखवाची शब्दों वर्तते उपसर्जनोपि वर्तते सर्वमपि अस्ति किंतु अत्र मुख शब्द प्राणिस्थम नास्ति समाधेतो अत्र ङीष प्रत्ययः न भवति एवं अविकारजम् इति किम् उक्तं वर्तते अविकारजम् विकारजम् न भवेत् यथा बहुगड्ढः बहुपिटकः बहवः गड्ढाः यस्याः सा बहुगड्ढा एवं बह्व्यः पिटकाः यस्य बहवः पिटकाः यस्य बहुपिटिका पिटका अत्र विकारजस्वरूपं वर्तते गड्ढत्वं विकारेण भवति पिटकत्वं विकारेण भवति इति कृत्वा अत्र न भवति यत्तस्यापि निषेधं भवति भाष्यकारः नैतदस्ति इयतावत् बहुगडुरिति अत्र अत इति अनुवर्तते अतः इत्यस्य अनुवर्तात् बहु गडुः इति रूपं न भवितुमर्हति बहवः गडवः यस्याः एवं बहुपिटका इत्यत्र यतो पिटकशब्दः बहुवचो वर्तते बहुवचस्य बहुवचः निषेधात्र वर्तते अतः एतदपि उदाहरणं नास्ति अत एव इदं तर्हि उदाहरणं बहुशोफा बहु शोफः बहुशोफः यस्याः सा बहुशोफा एवं रूपेण अत्र एतत् उदाहरणं वर्तते यतोहि अत्र शोफ इति शब्दः अत्र विकारेण प्राप्तः भवति इति कृत्वा अत्र तथा एतस्य ग्रहणं न क्रियते अग्रे तावत् तत्र यत् स्वरूपं वर्तते अतस्थं तत्र दृष्टञ्च इति स्वरूपं द्वितीयं स्वांगस्य लक्षणम् अतस्थं तत्र दृष्टं च अप्राणिस्थं प्राणिनिपि दृष्टं च स्वांगसंज्ञं भवति यथा दीर्घकेशीरत्या अत्र केशशब्दः प्राणिष्वपि वर्तते अप्राणिष्वपि वर्तते अप्राणिस्थं अप्राणिस्थं प्राणिदृष्टं च तदपि स्वांगसंज्ञं भवति तेन दीर्घकेशी गति दीर्घाः केशाः यस्याः सा दीर्घकेशीरत्या एव रूपेण अत्रापि अत्र ङीषप्रत्ययः भवति तस्य चेत् तत्तथा युतम् अप्राणिनः अपि स्वांगसंज्ञं भवति यथा दीर्घनासिकी अच्छा अप्राणिनः अपि स्वांगसंज्ञं भवति यथा अत्र नासिका शब्दः प्राणिवाची वर्तते किन्तु साम्प्रतम् अत्र अप्राणिषु तिष्ठति तथापि तत्र स्वांगं भवति यथा दीर्घा नासिका यस्याः अर्चाया सा अर्चा दीर्घनासिका तुंगनासिकी अर्चा एवं तुंगा नासिका यस्या सा तुंगनासिका अर्चा एवं रूपेण एतस्य विचारः अत्र संजातः एवं एतस्याः कारिकायाः व्याख्यानं भवता भाष्यकारेण विहितः अग्रे तावत् अत्र पृथक्कृत्यत्वेन विचारः भवति अथ उपसर्जन ग्रहणं किमर् सांगाच्चोपसर्जनादयः संयोगोपधात् इति सूत्रे अत्र उपसर्जन
ग्रहणम किमर्थम वर्तते, किमर्थम उत्सर्जन ग्रहणम। यतो हि बहुरी ही समासे तत्र उपसर्जन ग्रहणे कृतेपि दोषः एव कथम अंतरंगत्वादापि अदंतत्वाभावेन उपसर्जन ग्रहणाभावेपि अप्राप्तेश्च अतेव तत्पुरुषोपि न नय पूर्वकत्वेन अत्र सहन विद्यमान इति निषेधेन अप्राप्ते इति तत्र प्रश्नः। एतान् सर्वान् प्रश्नान् क्रोडीकृत्य अत्र समाधानम् एतस्य अग्रे भविष्यति भाष्यकारः। तत्र पुनः अपि एतस्मिन् विषये कश्चन पूर्वपक्षी कथयति, तद् अधिकृत्य अत्र वार्तिकं वार्तिककारस्य उत्सर्जन ग्रहणम् अनर्थकं बहुव्रीह्यधिकारात्, अर्थात् उत्सर्जन बहुव्रीहि समासे समासगतम यत् पदम तत् प्रायः उत्सर्जनं भवति कृत्वा अत्र उत्सर्जनत्वं स्वयमेव स्यात्, पृथक्तया उत्सर्जन ग्रहणस्य आवश्यकता नास्ति। उत्सर्जन ग्रहणं नर्तकं बहुव्रीहि अधिकारात्, उत्सर्जन ग्रहणं नर्तकं किं कारणं बहुव्रीहि अधिकार बहुव्रीहि इति प्रकृतम् अनुवर्तते, बहुव्रीहि इति प्रकृतम् अनुवर्तते, क्व प्रकृतम् बहुव्रीहिश्चान्तोदात्तात् इति सूत्रात् अत्र बहुव्रीहि इत्यस्य अनुवृत्तिर् तेन बहुवचनार्थं तर्हि उत्सर्जन ग्रहणं कर्तव्यं इति बहुवचः ग्रहणं स्यात्। अत्र बहुवच इति निषेध इति प्रतिषेधं वक्ष्यति तत् बहुवच ग्रहणम् अनुपसर्जन विशेषणं यथा विज्ञायेत बहुवच उपसर्जना न भवति, एतदर्थम् अत्र उत्सर्जन ग्रहणं भवति इति कश्चन एतस्य विषये तत्र समाधानं भिन्नतया वदति। तस्यैव अपरमपि पक्षम आदाय कश्चन वदति अत अक्रियमाण उत्सर्जन ग्रहणे कस्य बहुवच ग्रहणम विशेषणम स्या, यथा अत्र उत्सर्जन ग्रहणम न क्रियते तरी बहुवच ग्रहणम कस्य विशेषणम स्यात् इति विषये बहुव्रीहे इति वर्तते, बहुव्री विशेषणम विज्ञायेत अत्र बहुव्रीहे इत्यस्य अनुवर्तनम भवति, तरी बहुव्रीहि विशेषणम अत्र उत्सर्जन ग्रहणम बहुवच ग्रहणम विशेषणम बहुव्रीहे इति स्यात्। अस्ति च इदानीं कश्चित् अबहुवच बहुव्रीहि यदर्थः विधि उच्यते अस्ति, यः एवं भूतः शब्दः यत्र बहुव्रीहि समासः वर्तते किन्तु सः बहुवच शब्दः सः नास्ति, कः स्वडा स्वडी। अत्र अड् शब्दः वृश्चिकावयोविशेषः, अड् इति शब्दः वृश्चिकाया वृश्चिकायाः अवयवः कश्चन वर्तते। अत्र शोभना अडः शोभनः अडः यस्य यस्याः सा स्वडा तत्र वृश्चिका एवं रूपेण अत्र द्यच बहुव्रीहि वर्तते तत्र स्यात्। अत्र वैकल्पिकः अत्र ईष् प्रत्यये कृते स्वडा इति भवति स्वडी इति भवति, एवमर्थम् अत्र बहुवचग्रहणम् अत्र चरितार्थं भवति। बहुवजर्थम इति चेद स्वांग ग्रहणात् सिद्धम्, स्वांग ग्रहणम क्रियते तद् तद् बहुवच ग्रहणेन विशेषयिष्यामः, अत्र स्वांग ग्रहणम क्रियते तद् बहुवच ग्रहणेन तस्य विशेषणं वदिष्यामः, स्वांगात् बहुवचः न इति एव रूपेण तत्र व्याख्यानं भवति। यः एवं भूतः स्वांगवाचि शब्दः बहुवच वर्तते तदा अत्र निष्पत्तिः न भवति, एवं तर्हि अन्तोदात्तात् इति वर्तते, अन्तोदात्तात् इत्यस्यापि अनुवृत्ति स्यात् तदा उच्यते अनन्तोदात्तार्थः अयम् आरम्भः, यः अन्तोदात्तः नास्ति तत्रापि ङीष प्रत्यासात् एतदर्थम् एतत् सूत्रस्य आरम्भः वर्तते। बरुयधिकारात् स्वाङ्गस्य उपसर्जनत्वे लब्धे पुनः उत्सर्जन ग्रहणम अनुसर्जन मात्र परिग्रहणार्थम इत्यनंतोदात्तात् अपि ङीष प्रत्ययः भविष्यति, अतः न कश्चन दोषः। एतद् विषये अत्र कथयति, एवं तर्हि उत्सर्जन ग्रहणस्य निष्फलत्वं जातं वा? अनंतोदात्तार्थम् इति चेत् सहादिकृतत्वात् सिद्धम् इति वार्तिकं वर्तते। यद अयम सहन विद्यमान पूर्वाच्च इति अग्रे सूत्रं वक्ष्यति, अत्र इति प्रतिषेधं शास्ति, तद्ज्ञाप्यति आचार्यः अनन्तोदात्तादपि
अंगेश प्रत्यय भवति केवलं तो दत्तादेवन भवति अनेन ज्ञायते। एतस्य व्याख्यानं वदति कैयटः सहादीनां कृतः सहादिकृतः प्रतिषेधः तद्भाव सहादिकृतत्वं तस्मात् इत्यर्थः सहादिकृतत्वात् इत्यस्य व्याख्यानं सहादीनां कृतः इति सहादिकृतः सहादिकृतः प्रतिषेधः इति सहादिकृत प्रतिषेधः एवं सहादिकृतत्वात् इत्यस्य सहादिकृतः प्रतिषेधः तद्भाव सहादिकृतत्वं तस्मात् सहादिकृतत्वात् सहादि पूर्वस्य हि बहुव्रीहे पूर्वपद प्रकृति स्वरे शेष निघाते च नास्ति अन्तोदात्तो इति प्रतिषेधं न विदध्यात् इति भावः। अर्थात यदा बहुव्रीहि समासः भवति पूर्वपद प्रकृति स्वर भवति तेन शेष निघातः न भवति पूर्वपद स्वरे शेष निघाते अन्तोदात्तता तस्य अन्तोदात्तता न भवति अतः प्रतिषेधं अत्र न विदध्यात् इति प्रसिद्ध अनन्तोदात्तात् इति प्रसिद्धस्य आवश्यकता नास्ति। अग्रे तत्र वार्तिकं भवति स्वाङ्गसमुदायप्रतिषेधार्थं तर्हि उपसर्जन ग्रहणं कर्तव्यम् इति कश्चन समाधानं वदति। तदा उच्यते स्वाङ्गात् यथा स्यात् स्वाङ्गात् स्यात् स्वाङ्गसमुदायात् मा भूत् स्वांग समुदाय स्वांगात स्वांगात यथा स्यात् स्वांग समुदायान मा भूत कल्याण पाणिपादा अत्र पाणिपाद इति स्वांग समुदाय तस्मान् न भवति। प्रश्न भवति अग्रे तत्र अथ क्रियमाणेपि उपसर्जन ग्रहणे कस्मादेव अत्र न भवति अत्र कल्याण पाणिपादा इत्यत्र उपसर्जन ग्रहण क्रियमाणेपि अत्र कथं न भवति हेष प्रत्ययः। उच्यते स्वांगम ही एतत् उपसर्जनम् अत्र स्वांगम उपसर्जनम् भवति न स्वांग समुदाय स्वांग ग्रहणेन गृह्यते अत्र अत्र स्वांगम अत्र उपसर्जनम् ग्रहीतव्यम् किन्तु यः स्वांग समुदायः सः स्वांग पदेन तस्य ग्रहणं न भवति यथा जनपद समुदायः जनपद ग्रहणेन तस्य ग्रहणं न भवति काशी कौशलीया इति अत्र जनपद समुदायः वर्तते अत्र जनपद तद्वध्योश्च इति अत्र वुञ् प्रत्ययः न भवति अर्थात यह साक्षात तम अर्थम कथयति तदैव तदर्थकत्वेन तस्य ग्रहणं क्रियते। स्वांगवाची शब्दः अत्र केवलं पाणि शब्दः केवलं पाद शब्दः किन्तु पाणि पाद इति समुदाय स्वांगवाची न भवति इति कथनस्य आशयः। अतएव जनपद समुदायोपि जनपदत्वेन ग्रहणं तस्य विदेह काशी जनपदः कोशल जनपदः अत्र काशीश्च कोशलश्च इति काशी कोशलयो अत्र काशी कोशल कोशलयोः भावा काशी कोशलीया इति अत्र यद्यपि सर्वम् अस्ति किन्तु अत्र काशी कोशली जनपदसमुदायः अतः अत्र भूय प्रत्ययः न भवति। एतद् उच्यते एतदपि प्रयोजनं नास्ति अस्वाङ्गपूर्वादिति वर्तते अत्र स्वाङ्गपूर्वः न भवति तेन स्वांगं विशेषयिष्यामः अस्वांग पूर्वपदात् यत् स्वांगं तदन्तात् बहुव्रीहे यत्र पूर्वशब्दः स्वांगवाची न भवति अर्थात् पूर्वपदं यत्र अस्वांगवाची भवति उत्तरपदं स्वांगवाची भवति एवं भूतः यः बहुव्रीहि समस्तः शब्दः तत्र स्वांगान्तः तस्मात् अत्र ङीष प्रत्ययः यच्चात्र अस्वांगपूर्वपदात् परं स्वांगं न तदन्तः बहुव्रीहि यदन्तश्च बहुव्रीहि न तत् अस्वाङ्गपूर्वपदात् परम् इति स्वाङ्गम् किं तात्पर्यवितस्य अस्वाङ्गपूर्वपदात् परं यत् स्वाङ्गं तदन्तात् बहुव्रीहि भवति यच्च अत्र अस्वाङ्गपूर्वपदात् परं स्वाङ्गं वर्तते न तदन्तः बहुव्रीहि तत्र तदन्त बहुव्रीहि नास्ति अतः तस्य ग्रहणं न भवति तदन्तश्च बहुव्रीहि न तत् अस्वांग पूर्व पदात् परम् अर्थात अत्र कल्याण पाणि पादा इति यः समुदायः वर्तते तत्र कल्याण पाणि इति यः समुदायः सः यद्यपि अस्वांग पूर्व पदकः भवति शब्दः अयम् किन्तु सः तदन्त बहुव्रीहि तत्र नास्ति यदन्त बहुव्रीहि अत्र पाद शब्दः वर्तते
तत्स्वांग पूर्व नास्ति असंग पूर्व नास्ति तो स्वांग पूर्व वर्तते तपाड़ी शब्द अभी स्वांग वाची वर्तते तत् पूर्व वर्तते अतः एतस्य प्रवृत्ति न भवति इत्यादि एवमेव अत्र काशयश्च कोशलाश्च इति काशिकोशलाः काशिकोशलेषु भवः भवः तत्र भवः एवं रूपेण उच्यते तर्हि काशिकोशलीया इति उच्यते एवं रूपेण एतस्य स्वरूपं जायते एवं अत्र विचारः भवति एतस्मिन् विषये अपि कश्चन विचारः आयाति ननु च तत्पूर्वस्मिन् योगे बहुव्रीहि विशेषणम् पूर्वस्मिन् योगे अर्थात् एतस्मात् सूत्रात् प्राक् यत् सूत्रं वर्तते किञ्च तत्सूत्रमस्ति तत्सूत्रं वर्तते अस्वाङ्गपूर्वपदात्वा एवं बहुव्रीहिश्चान्तोदात्तात् अस्वाङ्गपूर्वपदात्वा इत्येव रूपेण वर्तते तत् विषये अत्र अत्र प्रश्नः जायते स्वाङ्गाचोपसर्जनात् इत्यत्र अस्वाङ्गपूर्वपदात् इत्यत्र अस्वाङ्गपूर्व इत्यस्यापि अनुवृत्तिर्भवति बहुव्रीहिश्चान्तोदात् इत्येतत् बहुव्रीहि इत्यस्य अनुवृत्तिर्भवति तद्रीत्या एतद् वदति इत्यर्थः अत्र पूर्वपद विशेषण तत् न स्वांगम अस्वांगम पूर्व पूर्वम पदम इति पूर्वपदम अस्वांगम पूर्वपदम अस्वांग पूर्वपदम अस्वांग पूर्वपदात् अर्थात यं भूतः शब्दः स्यात् अंगस्वांगवाची यत्र अस्वांगवाची पूर्वपदम भवेत् एवं भूतः बहुव्रीहि समासः कथम तादिति वर्ततेन बहुव्रीहिं विशेषयिष्यामः अस्वांगात् पूर्वपदात् परं यत् अत्तान्तं तदन्तात् बहुव्रीहे इति एतस्य पंक्तेः अर्थः अत्र करणीयः अग्रे तावत् भाष्यकरः सिद्धान्ततः वदति किं वदति इदं तर्हि प्रयोजनम् अत्र बहुव्रीहेः इति वर्तमानः उपसर्जनग्रहणम् उपसर्जनमात्रात् यथा स्यात् यथा निष्केशी यूका अत्र केश एवम् अतिकेशी अत्र केशान् निष्क्रान्त अत्र एवं रूपेण अत्र निष्केशी इत्यत्र निष्केशी यूका अतिकेशी माला एवं रूपेण अत्र निर्गताः केशाः केशात् निष्क्रान्त केशात् केशेभ्यः निष्क्रान्त इति निष्केशी यूका एवं केशान अतिक्रांत केशान केशेभ्य निर्गता इति निष्केशी युगा एवं केशान अतिक्रांत इति अतिकेशी माला एवं रूपेण अत्र स्वरूपम अत्र वर्तते इत्थम एतस्य सूत्रस्य विवेचनम् अत्र संजातम् अग्रे सूत्रमस्ति नासिको दरौष्ठ जंघा दंत कर्ण श्रृंगाच इति सूत्रम वर्तते एतस्य सूत्रस्यापि व्याख्यानमत्र वयं पूर्वं काशिका दृष्ट्या जानीमः अनन्तरं भाष्यग्रन्थं पश्यामः अत्र काशिकाकारः एतस्य सूत्रस्य विवेचन विषये किं वदति इति तावत् वयं पश्यामः काशिकाकारः कथयति स्वाङ्गाच्योपसर्जनात् इति सर्वं अत्र अनुवर्तते तथा स्वाङ्गाच्योपसर्जनात् असंयोगोपधात् इति सूत्रे इति सूत्रात् स्वाङ्गाच्योपसर्जनात् इत्यंशः अत्र अनुवर्तते तो स्वाङ्गवाची उपसर्जनं यत् यः नाशिकाशब्दः उदरशब्दः ओष्ठशब्दः जङ्घाशब्दः दन्तशब्दः कर्णशब्दः शृङ्गशब्दः एतेभ्यः अत्र कीशप्रत्ययः भवति बहुवजलक्षणसंयोगोपधलक्षणे च प्रतिषेधे प्राप्तिवचनम् बहुवजलक्षणविषयेऽपि प्रतिषेधः प्राप्नोति संयोगोपधलक्षणे च प्रतिषेधः भवन्ति यथा शृङ्गशब्दः दन्तशब्दः कर्णशब्दः ओष्ठशब्दः जङ्घाशब्दः एते सर्वे शब्दाः कीदृशाः सन्ति एते संयोगोपधाः वर्तन्ते
एवं बहुवच वर्तते नासिक इति शब्दः। अतः एते भ अपि तत्तत् कार्यं भवेत् इति कृत्वा एतत् सूत्रम् अत्र जातं वर्तते। बहुवच लक्षणे संयोगद लक्षणे च प्रतिषेधे प्राप्ते वचनम्। सह नय विद्यमान लक्षणस्तु प्रतिषेधो भवति। सह नय विद्यमान लक्षणः यः प्रतिषेधः स भवति तस्य बाधा न जायते। नासिकाद्यन्तात् प्राद्वितिके स्त्रियां वा घींश प्रत्ययः भवति। अर्थात् नासिकान्तः उदरान्तः ओष्ठान्तः जंघान्तः दन्तान्तः कर्णान्तः श्रृंगान्तः यः शब्दः एते सर्वेऽपि शब्दाः स्त्रियां तत्र घींश प्रत्ययं लभन्ते। यथा तुंगा नासिका यस्याः स अत्र वैकल्पिका अत्र वैकल्पिका अत्र घींश प्रत्ययः तेन तुंगनासिकी इति भवति। पक्षे तुंगनासिका इति जायते। एवं तिलम उदरे यस्याः स तिलोदरी तिलोदरा। बिम्बम ओष्ठम यस्याः स बिम्बोष्ठी बिम्बोष्ठ। दीर्घा जिह्वा यस्याः स दीर्घजिह्वी दीर्घजिह्वा। एवं समाः दन्ताः यस्याः स समदन्ती समदन्त। एवमेव चारुकर्णौ यस्याः सा चारुकर्णी चारुकर्णः। तीक्ष्णं शृङ्गं यस्याः सा तीक्ष्णशृङ्गी तीक्ष्णशृङ्ग्या। एवं रूपेण एतेषां प्रयोगाणां तत्र उदाहरणं प्रत्युदाहरणादिकं तत्र वर्तते। अग्रे तावत् अत्रैव विचारः भवति। अत्र तीक्ष्णशृङ्गी यदेतवे पुच्छाच्येति वक्तव्यम्। अर्थात् पुच्छशब्दस्यापि कल्याणं कल्याणं पुच्छं यस्या स कल्याणपुच्छी कल्याणपुच्छ। एवं कर्मणि विषशरेभ्यो नित्यं कवरशब्दात् मणिशब्दात् विषशब्दात् शरशब्दात्। अत्र वैकल्पिकं कार्यं न भवति नित्यं कार्यं भवति। अर्थात् नित्यम् अत्र एभ्यः शब्द एतत् पूर्वेभ्यः शब्देभ्यः अत्र ईश प्रत्ययः विकल्पेन भवति। कवरपुच्छी मणिपुच्छी विषपुच्छी शवर शरपुच्छी एवं भूताः एते सर्वे शब्दाः अत्र कथिताः। अग्रे तत्र उपमानाच्च पक्षाच्च पुच्छाच्च। उपमानविषये यदा पक्षशब्दः अथवा पुच्छशब्दः भवति तदापि तत्र नित्यम् ईश प्रत्ययः भवति। यथा उलूकपक्षीसेना उलूक उलूकस्य पक्षः इति उलूकपक्षः उलूकपक्ष इव पक्षः यस्याः सा उलूकपक्षीसेना। एव उलूकपुच्छी शाला इति रूपद्वयमपि भवति। अर्थात् वैकल्पिकः अत्रापि तत्र कार्यं जायते। अत्र विचारयन् वदति भाष्यकारः नासिकादीनां विभाषायां पुच्छाच्च। नासिकादि नासिकादीनां यः वैकल्पिकेन अत्र विधानं गीष प्रत्ययस्य भवति तद्विधानं पुच्छशब्दादपि भवति। यथा कल्याणपुच्छी कल्याणपुच्छ कवरमणिविषशरेभ्यो नित्यं कवरशब्दात् मणिशब्दात् विषशब्दात् शरशब्दात् अत्र नित्यं भवति। यदा अत्र अर्थात् कवर पूर्वकात् पुच्छ शब्दात् मणिपूर्वकात् पुच्छ शब्दात् विषशब्द पूर्वकात् पुच्छ शब्दात् शरशब्द शरपूर्वकात् पुच्छ शब्दात् अत्र नित्यं ईश प्रत्ययः भवति। तेन कवरपुच्छी कवर मणिपुच्छी विषपुच्छी शरपुच्छी एवं रूपेण अत्र विचार संजाता। अग्रे तावत् वार्तिकं भवति उपमानात् पक्षाच्च पुच्छाच्च। उपमानात् पक्षात् पक्षाच्च पुच्छाच्च। तथा उपमान उपमानात् पक्षात् पुच्छशब्दात् अत्र ङीष प्रत्ययः भवति। यथा उलूक पक्षी उलूक इव पक्ष पक्षे यस्याः सा उलूकपक्षी शाला पक्ष उलूक इव उलूकस्य पक्षाः इति उलूकपक्षाः उलूकपक्ष इव पक्षाः यस्याः सा उलूकपक्षीशाला उलूकपुच्छीषेन। उलूकस्य पुच्छम् इति लोकपुच्छौ लोकपुच्छैव पुच्छं यस्याः सा उलूकपुच्छी। अत्र बहुव्रीहिसमासौ उपमानत्वेन अनन्तरम् अत्र अनेन कार्यं जायते। नासिकादिभ्यो विभाषायाः सह न पूर्वमान
सह नय विद्यमान पूर्वेभ्य प्रतिषेध विप्रतिषेध है तथा नासिकादिभ्य विभाषाया सह नय विद्यमान पूर्वेभ्य प्रतिषेध भवति विप्रतिषेध है। अर्थात अत्र कार्यम जायते अन्यत्र न जायते। नासिकादिभ्य विभाषाया अवकाशा कल्याण नासिकी कल्याण नासिका सहने पूर्व लक्षण से प्रतिषेध से अवकाश वर्तते सुमुखा अमुखा विद्यमान मुखा ची इह उभयम् प्राप्नोति स नासिक अनासिका विद्यमान नासिका इत्यत्र अत्र दोन उभयो प्राप्तिर्भवति किंतु सहने विद्यमान पूर्व प्रतिषेधात्र होति तेन प्रतिषेध सत्वात् अत्र स नासिक अनासिका विद्यमान नासिका इत्येव प्रयोग होति अत्र अन्यत्र कार्यम न जायते। तो नैव युक्तः विप्रतिषेधात् विप्रतिषेधः वैकल्पिकः नो नस्विचीनः नास्ति तर्हि किं जायते तत्र प्रश्नः भवति। तत्र उच्यते अत्र उच्यते सः प्रतिषेध विप्रतिषेध विप्रतिषेधयोश्च अयुक्तः प्रतिषेध विप्रतिषेधयो प्रतिषेधः अयुक्तः अयम विधि नै मृदुना मृदुनामिव कार्पासानां कृतः प्रतिषेध विषयः आरभ्यते मृदुनाम इव कार्पासानां कृतः प्रतिषेधः प्रतिषेध विषयः प्रतिषेध विषय आरभ्यते अयम न मृदूना कर्पासा कृत प्रतिषेध विषय आरभ्यते सत् स यथैव बहुवज लक्षण संयोगवत लक्षण च प्रतिषेध बाधते एवं ही सह न विद्यमान लक्षण बाधे तो उभय और बाधा तथा बहुति प्रश्न भवति तत्र का गति का तरी गति सत्र का गति सैत् अथ विधेरपि बलवत्ते प्रतिषेधा भाव इति मन्यते तस्मिन् विषये उच्यते इह तावन नासिको दर इति बहुवज लक्षण प्रतिषेध प्राप्नोति स नय विद्यमान पूर्व पूर्व क्षण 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 पूर्व क्षण लश्च पूर्व पूर्व क्षण सहन विद्यमान पूर्व लक्षण एवं अत्र शब्दस्य काचन स्थिति भिन्ना वर्तते वदामस्तावत् अत्र उच्यते किमस्ति तावत् अत्र किमस्ति नासिकादिभ्य विभाषाया सहन विद्यमान पूर्वे प्रतिषेधः विप्रतिषेधन इत्युक्तम् नासिकादिभ्य विभाषायाः सहन विद्यमान पूर्वे प्रतिषेध भवति कथम भवति विप्रतिषेधे नासिकादिभ्य विभाषायाः अवकाशः भवति कल्याणनासिकी कल्याणनासिका सहन पूर्वमान लक्षणस्य प्रतिषेधस्य अवकाशः वर्तते सम्मुखा अमुखा विद्यमान मुखा अत्र स नासिका अनासिका विद्यमान नासिका अत्र उभयोः प्राप्तिर्भवति सहन पूर्वान पूर्वेभ्य प्रतिषेधः भवति विप्रतिषेधन नैष युक्तो विप्रतिषेधं विधि सह प्रतिषेधः विधि विप्रतिषेधयोश्च युक्तः विप्रतिषेधः अत्र कश्चन वदति तदागते अयमपि विधि न मृदूनां कर्पासानां कृतः इति प्रतिषेध विषय आरभ्यते अतः तत्र तथा कार्य संपन्ना अत्रापि करणीयम् स यथैव बहुवज लक्षण संयोग लक्षण च प्रतिषेधं बाधते एवं हि सह न विद्यमान लक्षणमपि बाधेत तत्र प्रश्न भवति का तर्हि गति स्यात् अर्थात किं स्वरूपं तस्य स्यात् विधेर बलवत्व प्रतिषेधा भाव यदा विधेय बलवत्व भवति तदा विप्रतिषेधस्य अभावः स्वयमेव जायते। उच्यते इह तावन नासिको दर इति कथम स्यात् चते बहुवज लक्षण से प्रतिषेध प्राप्नोति सह नास्य सह नय विद्यमान पूर्व लक्ष पूर्व क्षणश्च एवं तत्र विचार्यते इह तावन नासिको दर इति नासिको दर इत्यत्र किं स्यात् उच्यते बहुवज लक्षण अजयो एवं अत्र समाधानम् बहुवज लक्षण से प्रतिषेध प्राप्त नहीं सह नय
विद्यमान पूर्व लक्षणश्च उच्यते पुरस्ताद बाधा अनंतार विधिन बाधन्ते इत्येष इयम् परिभाषा बहुवज लक्षणम् प्रतिषेधम् बाधिष्यते पुरस्ताद अनंतरान् विधिन बाधन्ते नोत्रान् इति परिभाषया एव विकल्पेन बहुवज लक्षणम् प्रतिषेधम् कथयिष्यामि यद्यतो तो इत्थम अग्र तावत विचार होती बहुवच लक्षण से प्रतिषेध प्राप्त सह न सह नय विद्यमान पूर्व लक्षण तदा उच्यते पुरस्ताद अवादान विधि बाधनते नोत्तरान इति रीत्या अत्र पुरस्ताद अवाद अनंतरान विधि ने बाधन अनंतर यह विधि तस्य बाध होती उत्तर विधे स्रवा उत्तर स्रवे उत्तर विधे अत्र बाधनते इति का तात्पर्य तो इयम् विभाषा बहुवच लक्षण प्रतिषेधम बाधिष्यते सह नय विद्यमान लक्षण च न बाधिष्यते इत्थम तत्र ओष्ठ जंघा दंत कर्ण श्रृंगाच्चेति अत संयोग लक्षणस्य प्रतिषेध्य प्राप्नोति सह नय विद्यमान पूर्व लक्षणस्य इत्यस्य प्रतिषेध प्राप्नोति किंतु अत्र एतत् सूत्रं तत् कार्यं करोति तत्र अपरापि काचन परिभाषा वर्तते मध्ये अबाधः पूर्वान् विधिन् बाधन्ते नोत्रान इति इयम् परिभाषा संयोगद लक्षणं प्रतिषेधं बाधिष्यते सह न पूर्व विद्यमान पूर्व लक्षणं च न बाधिष्यते एवं रूपेण अत्र भूयान सुष्ठु च विचारः संजातः अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।